भगवते वासुदेवाय। ॐ नमो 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 भगवते वासुदेवाय। न च शक्नोम्यवस्थातुं न च शक्नोम्यवस्थातुं न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः भ्रमतीव च मे मनः भ्रमतीव च मे मनः निमित्तानि च पश्यामि निमित्तानि च पश्यामि निमित्तानि च पश्यामि विपरीतानि केशव विपरीतानि केशव विपरीतानि केशव न च श्रेयोऽनुपश्यामि न च श्रेयोऽनुपश्यामि न च श्रेयोऽनुपश्यामि हत्वा स्वजनमाहवे हत्वा स्वजनमाहवे हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न काङ्क्षे विजयं कृष्ण न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च न च राज्यं सुखानि च न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं नो राज्येन गोविन्द किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा किं भोगे जीवितेन वा किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितं नो येषामर्थे काङ्क्षितं नो येषामर्थे काङ्क्षितं नो राज्यं भोगाः सुखानि च राज्यं भोगा सुखानि च राज्यं भोगा सुखानि च तैमे अवस्थिता युद्धे तयि मे अवस्थिता युद्धे तयि मे अवस्थिता युद्धे प्राणान् त्यक्त्वा धनानि च प्राणां त्यक्त्वा धनानि च प्राणां त्यक्त्वा धनानि च आचार्याः पितरः पुत्राः आचार्या पितरः पुत्रास् आचार्या पितरः पुत्रास् तथैव च पितामहाः तथैव च पितामहः तथैव च पितामहः मातुलाः श्वशुराः पौत्राः मातुला श्वशुरा पौत्राः मातुला श्वशुरा पौत्राः श्यालाः सम्बन्धिनस्तथा श्याला सम्बन्धिनस्तथा श्याला सम्बन्धिनस्तथा एतान्न हन्तुमिच्छामि एतान्न हन्तुमिच्छामि एतान्न हन्तुमिच्छामि घ्नतोऽपि मधुसूदन घ्नतोऽपि मधुसूदन घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य अपि त्रैलोक्यराज्यस्य अपि त्रैलोक्यराज्यस्य हेतोः किं नो मही कृते हेतोः किं नो मही कृते हेतोः किं नो मही कृते निहत्य धार्तराष्ट्रान्नः निहत्य धार्तराष्ट्रान्नः निहत्य धार्तराष्ट्रान्नः का प्रीतिः स्यात् जनार्दन का प्रीतिः स्यात् जनार्दन का प्रीतिः स्यात् जनार्दन पापमेवाश्रयेदस्मान् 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 हत्वैतानाततायिनः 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 तस्मान्नार्हा वयं हन्तुम् तस्मान्नार्हा वयं हन्तुम् तस्मान्नार्हा वयं हन्तुम् धार्तराष्ट्रान् सबान्धवान् धार्तराष्ट्रान् सबान्धवान् धार्तराष्ट्रान् सबान्धवान् स्वजनं हि कथं हत्वा स्वजनं हि कथं हत्वा स्वजनं हि कथं हत्वा सुखिनः स्याम माधव सुखिनः श्याम माधव सुखिनः श्याम माधव यद्यप्येतेन पश्यन्ति यद्यप्येतेन पश्यन्ति यद्यप्येतेन पश्यन्ति लोभोपहत चेतसः लोभोपहत चेतसः लोभोपहत चेतसः कुलक्षयकृतं दोषम् कुलक्षयकृतं दोषम् कुलक्षयकृतं दोषम् मित्रद्रोहे च पातकम् मित्रद्रोहे च पातकम् मित्रद्रोहे च पातकम् कथं न ज्ञेयमस्माभिः कथं न ज्ञेयमस्माभिः कथं न ज्ञेयमस्माभिः पापादस्मान् निवर्तितुम् पापादस्मान् निवर्तितुम् पापादस्मान् निवर्तितुम् कुलक्षयकृतं दोषम् कुलक्षयकृतं दोषम् कुलक्षयकृतं दोषम् प्रपश्यद्भिर्जनार्दन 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 कुलक्षये प्रणश्यन्ति कुलक्षये प्रणश्यन्ति कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः कुलधर्माः सनातनः कुलधर्माः सनातनः धर्मे नष्टे कुलं कृत्स्नम् धर्मे नष्टे कुलं कृष्णम् धर्मे नष्टे कुलं कृष्णम् अधर्मोऽभिभवत्युत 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 अधर्माभिभवात् कृष्ण अधर्माभिभवात् कृष्ण अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः प्रदुष्यन्ति कुलस्त्रियः
प्रदुष्यन्ति कुलश्रियः स्त्रीषु दुष्टासु वार्ष्णेय स्त्रीषु दुष्टासु वार्ष्णेय स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः जायते वर्णसङ्करः जायते वर्णसङ्करः सङ्करो नरकायैव सङ्करो नरकायैव सङ्करो नरकायैव कुलघ्नानां कुलस्य च कुलघ्नानां कुलस्य च कुलघ्नानां कुलस्य च पतन्ति पितरो येषाम् पतन्ति पितरो येषाम् पतन्ति पितरो येषाम् लुप्तपिण्डोदकक्रियाः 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 दोषैरेतैः कुलघ्नानाम् दोषैरेतैः कुलघ्नानाम् दोषैरेतैः कुलघ्नानाम् वर्णसङ्करकारकैः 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 उत्साद्यन्ते जातिधर्माः उत्साद्यन्ते जातिधर्माः उत्साद्यन्ते जातिधर्माः कुलधर्मा च शाश्वताः कुलधर्माश्च शाश्वताः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणाम् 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 मनुष्याणाम् जनार्दन मनुष्याणाम् जनार्दन मनुष्याणाम् जनार्दन नरके नियतं वासो नरके नियतं वासो नरके नियतं वासो भवतीत्यनुशुश्रुमा भवतीति अनुशुश्रुमा भवतीति अनुशुश्रुमा अहो बत महत्पापम् अहो बत महत्पापम् अहो बत महत्पापम् कर्तुम् व्यवसिता वयम् कर्तुम् व्यवसिता वयम् कर्तुम् व्यवसिता वयम् यद्राज्यसुखलोभेन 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 हन्तुम् स्वजनमुद्यताः हन्तुम् स्वजनमुद्यताः हन्तुम् स्वजनमुद्यताः यदि नाम प्रतीकारम् यदि माम प्रतीकारम् यदि माम प्रतीकारम् अशस्त्रम् शस्त्रपाणयः अशस्त्रम् शस्त्रपाणयः अशस्त्रम् शस्त्रपाणयः धार्तराष्ट्रारणे हन्य धार्तराष्ट्रारणे हन्युस् धार्तराष्ट्रारणे हन्युस् तन्मे क्षेमतरम् भवेत् तन्मे क्षेमतरम् भवेत् तन्मे क्षेमतरम् भवेत् सञ्जय उवाच सञ्जय उवाच सञ्जय उवाच एवमुक्त्वार्जुनः सङ्ख्ये एवमुक्त्वार्जुनः सङ्ख्ये एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्थ उपाविशत् रथोपस्थ उपाविशत् रथोपस्थ उपाविशत् विसृज्य सशरम् चापम् विसृज्य सशरम् चापम् विसृज्य सशरम् चापम् शोकसंविघ्नमानसः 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 हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे